शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजानन पद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे। अस्य श्री महागणपति सहस्रनाम स्तोत्रमाला मन्त्रस्य गणेश ऋषिः महागणपति देवता नानाविधानि छन्दांसि ओमिति बीजम् तुङ्गमिति शक्तिः स्वाहा शक्तिरिति कीलकम् श्री महागणपति प्रसाद सिद्ध्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः। ध्यानम् गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रम् बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशम् पशुपतिसुतमीशं विघ्नराजं नमामि। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननायकः सुमुखो दुर्मुखो बुद्धो विघ्नरा